वैतालिकापद्धतिः नवमी नमस्ते पादुके पुंसां संसारा यदा रोहस्य वेदान्ता वन्दी वैतालिकाः स्वयं नमस्ते पादुके पुंसां संसारा यदा रोहस्य वेदान्ता वन्दी वैतालिकास्वयम् उचितमुपचरिष्यन् रङ्गनाथप्रभाते विदिशिवसनकाध्यान् चरणकमलसेवा चरणकमलसेवासौख्यसाम्राज्य भाजाम् प्रथमवीत भागम् पादुकामाद्रियेताः पद्माजुष्टं भजतु चरणम् पादुका लब्धवारा प्रत्यासन्नास्तव परिजनाः प्रातरास्तान योग्याः अर्धोन्मेषादधिकशुभगामर्ध तव नयनयोर्नात पश्यन्तु शोभाम् उपनमति मुहूर्तम् शेषसिद्धान्त तदिह चरण रङ्गनाथ त्वयैषा मृदुपदम् अधिरूढा मञ्जुभिः सिञ्जितैस्वै उपदिशतु जनानामुत्सवारम्भवार्ताम् रङ्गादीशा मरुद्गणस्य मकुठा धाम्नाय बृन्दस्य वा प्रत्यानीया समर्पित विधिमुखेर्वाराक्रमादागतैः वाहारोहाण सम्यग् विनेतुम् क्षमा लीला स्पृशतु ते पादाम्बुजम् पादुका तं क्रमेण बहुधा नीयुतुम् विधीनाम् अर्धं द्वितीयमिदम् अङ्कुरितं तवाह्नः नीला सखीपनीय निवेश्यमाना मङ्क् प्रभो त्वरयते मणिपादुका त्वाम् दिव्याप्रसोभिरुपदर्शित दीपवर्गे रङ्गादिराजशुभगे दी रजनीमुखेऽस्मिन् संरक्षिणी चरणयो सविलासवृत्तिः नीराजना सनमसो नयतु स्वयम् त्वाम् आसनादुचितमासनान्तरम् रङ्गनाथ यदि सन्नतेन विधिना समर्पिताम् सप्रसादमधिरोह प्रसादमधिरोह पादुकाम् प्राजलिस्वाम प्रणमति मदनो देवशुद्धांत पणिपतिशयनीय प्राप्ययिशील पदकमलम ते पादुका पर्युपस्तामंदी वच सा सृहत संकें अभीसरंगनाथ प्रतिपोगया पाद पादुकेतीगमवंदी वचसा सृहीत समये, समये, संके అభిసరతి రంగనాథ ప్రతిపదోగయా పాదూకేవతి పాదుకా సహస్రే వైతాళిక పద్ధతి నవమి